भूषणसारे उच्यते अत्र मानम् उपदर्शयन् घटं जानाति इत्यादौ द्वितीयायाः विषयतायां लक्षणेति बहु आकुलं वदतो नैयायिकादीन् प्रति आह सुपां कर्मेति। अयं भावः सुपां कर्मादयोऽभ्यर्थाः संख्यायैव तथाति यं प्रसिद्धो नियमस्तत्र नियमः प्रकृतेषु वा। द्वितीयायाः कर्म अर्थः, तृतीयायाः कर्ता करणञ्च अर्थः, चतुर्थ्याः सम्प्रदानमर्थः, पञ्चम्याः अपादानमर्थः, षष्ट्याः सम्बन्धः अर्थः इत्यादि उक्तं। तत्र प्रमाणं दर्शयितुमिच्छन् भूषणसारकारः वार्तिककारिकाम् अवतारयति। पुनः द्वितीयायाः कर्मत्वम् इत्यादि अर्थं वदन्तः, क्वचित् विषेदा इत्याद्यर्थं वदन्तः नैयायिकान् प्रति वदति। अत्र मानम् उपदर्शयन् घटं जानाति इत्यादौ द्वितीयायाः विषेदायां लक्षणेति बहु आकुलं वदतो नैयायिकादीन् प्रति वदति। सुपां कर्मादयोऽप्यर्थाः इति भाष्यात्। भाष्ये वार्तिक अवतार्य व्याख्यातम्। एतत् विचारयामः। द्वितीयायाः कर्म अर्थः, तृतीयायाः इत्यादि कथं ज्ञायते? भाष्ये एवं वार्तिकमस्ति सुपां कर्मादयोऽप्यर्थाः इति। परन्तु घटं जानाति इत्यत्र ज्ञानं किं ज्ञानं गुणः भवति। ज्ञानस्य आश्रयः, ज्ञानस्य विषयः भवति घटः। एवञ्च ज्ञानम् इति जानाति इत्यत्र ज्ञानमिति क्रिया अस्ति इति वैयाकरणः। परन्तु ज्ञानम् इत्यादिषु कः व्यापारः? व्यापारः द्रष्टुं नैव शक्यते, व्यापारः अवगन्तुं नैव शक्यते। केवलं ज्ञानस्य विषयः भवति इत्येव। घटं जानाति इति वयं वदामः तर्हि घटः ज्ञानस्य विषयो भवति इत्येव अर्थं वयं स्वीकुर्मः इति स्वीकृत्य नैयायिकाः वदन्ति द्वितीयायाः विषयतायां लक्षणा। लक्षणया द्वितीयायाः विषयता अर्थः इति वदन्ति ते। तैः यदुच्यते तद् बहु आकुलं भवति इत्येव अत्र उच्यते। किं शास्त्रमर्यादा अतिक्रमात् आकुलम् इति भूषणसारकारः वदति। एवं तान् प्रति वदति भाष्ये वार्तिके च कर्मादयः उक्ताः। एवञ्च मुनीनां वचनम् अतिक्रम्य कीदृशम् अर्थं भवन्तः स्वीकुर्वन्ति तद् उचितं न इत्याशयेन सुपां कर्मादयोऽप्यर्थाः संख्याचैव तथा त्रिण्यां प्रसिद्धो नियमस्तत्र नियमः प्रकृतेषु वा इति वार्तिक तद्भाष्याभ्यां कर्मादयवाच्यतायाः तन्नियमस्य च लाभः। वार्तिकमस्ति, वार्तिकस्य भाष्यमपि अस्ति। एवञ्च वार्तिकभाष्याभ्यां कर्मादेः वाच्यत्वं व्यवस्थापितं। तथा हि सौजसमोच्चष्टाभ्यां इत्यादिसूत्रं कर्मणि द्वितीया इत्यादिसूत्राणि द्वेकयोर्दिवेच्चनैकवचने इत्यादिसूत्रम् एतेषां सर्वेषां तद्वत् लेस्य तिप्तश्चि इत्यादिसूत्राणां तान्येकवचनद्विवचनबहुवचनान्येकशः इति सूत्रम् इत्यादेः
सर्वस्यापि एकवाक्यता अस्ति एवञ्च एकवाक्यतया कर्मादेः तत्तत् संख्यायाश्च वाच्यता लिप्यते। इदानीं द्वितीय अस्ति, द्वितीयायाः अर्थः कर्म, पुनः द्व्ययोर्द्विवचनैकवचने इति सूत्रेण एकवाक्यतया कर्मणः द्वित्वे द्विवचनं, कर्मणः एकत्वे एकवचनं, कर्मणि द्वितीय एवञ्च द्वितीया प्रत्ययस्य द्वितीयायाम् एकवचनं भवति तर्हि अम्प्रत्ययः भवति तर्हि एकत्वविशिष्टकर्म, द्विवचनं तर्हि द्वित्वविशिष्टं कर्म, बहुवचनं तर्हि बहुत्वविशिष्टं कर्म इत्याद्यर्थाः। एवञ्च कर्मादेः पुनः कर्मानिष्ठसंख्या च तत्र वाच्यतया भवति। एवञ्च कर्मादेः कर्मादेः कर्मानिष्ठसंख्याश्च वाच्याः एवञ्च तेषां वाच्यता लिप्यते। पुनः तत्र नियमः अपि लिप्यते, तथा तन्नियमश्च द्विविधो लिप्यते। द्विविधः नियमः, एकः नियमः शब्दनियमः, अपरः नियमः अर्थनियमः। एवञ्च द्वितीया कर्मण्येव तृतीया करणे एव इत्येवमादिः शब्दनियमः। एवञ्च कः शब्दः प्रयोक्तव्यः? द्वितीयाविशिष्टः शब्दः, तर्हि सः शब्दः कर्मण्येव, द्वितीया कर्मण्येव, तृतीया करणे एव, एवं करणे एव, कर्तृतीया तर्हि कर्तरि एव इत्यादि नियमः शब्दनियमः। पुनः कर्मणि द्वितीया एव अर्थं स्वीकृत्य नियमः उच्यते। कर्म भवति तर्हि तत्र द्वितीया प्रयोक्तव्या, करणं तर्हि तृतीयैव, एवञ्च कर्मणि द्वितीयैव करणे तृतीया एव इति अर्थनियमः। उभयथापि सिद्धनियमविरुद्धं लक्षणादिकम् असाधुत्वप्रयोजकमिति यज्ञे कर्मणि नान्यतं वदेत् इति निषेधविषयो भवत्येव इति स्वेच्छया लक्षणापि विभक्तौ अप्रयोजिकैव। एवञ्च उभयथा नियमः सिद्धः, एवञ्च तादृशनियमस्य विरुद्धं लक्षणादिकं स्वीकुर्वन्तः मीमांसकाः याज्ञे कर्मणि नान्यतं वदेत् इति न्यायं लङ्घयन्ति। एवं तादृशलङ्घनेन यथा अर्थः स्वीकर्तव्यः तथैव अर्थः शास्त्रानुसारेण स्वीकर्तव्यः। एवं मुनित्रयस्य विधिं अतिलङ्घ्य अर्थः न स्वीकर्तव्यः। एवं अर्थः स्वीक्रियते तर्हि नान्यतं वदेत् इति कथनस्य इति न्यायस्य मीमांसकमतस्य लङ्घनं स्यात्। एवं तत्रापि तादृशरीत्या विज्ञाय वाक्यप्रयोगेपि प्रायश्चित्तमपि करणीयं स्यात् इति सूचना। अतः स्वेच्छया लक्षणा नैव प्रयोक्तव्या, एवञ्च स्वेच्छया लक्षणा स्वीकृत्य तादृशलक्षणया विभक्तिः अपि न प्रयोक्तव्या। एवञ्च स्वेच्छया कल्पिता लक्षणा विभक्तौ अप्रयोजिका। तत्र नैयायिकानामपि पूर्विकाः वृत्थनैयायिकाः किं वदन्ति? विभक्तौ न लक्षणा, विभक्तौ न लक्षणा इत्येव नैयायिकवृत्तानां व्यवहारः। एवं
सुबर्थनिर्णयः अत्र समाप्तः। यङ्गोजिभट्टात्मककौण्डभट्टविरचितस्य वैयाकरणभूषणसारस्य सुबर्थनिर्णयः अत्र समाप्तः। अत्र अस्माकं व्याख्यानमपि तद्विषये समाप्तम्। अनन्तरं नामार्थनिर्णयः। अत्र मूले उच्यते अथ नामार्थमाह एकं द्विकं त्रिकं चाथ चतुष्कं पञ्चकं तथा नामार्थ इति सर्वेऽपि पक्षाः शास्त्रे निरूपिताः। अस्माकं व्याकरणशास्त्रे एकं द्विकं त्रिकं चतुष्कं पञ्चकमिति नामार्थविषये पञ्चपक्षाः निरूपिताः सन्ति। तत्र एकम् इत्युक्ते जातिः एव, पञ्चकम् इत्युक्ते जातिः, व्यक्तिः, लिङ्गं, संख्या, कारकम्। जातिः एव नामार्थ इति प्रथमपक्षः। तत्र एकः नामार्थः। द्विकं नामार्थ इत्यत्र जातिः व्यक्तिश्च एवञ्च द्वौ अर्थौ नाम्नः। त्रिकम् इत्यत्र जातिः, व्यक्तिः, लिङ्गम् इति त्रयः अर्थाः। चतुष्कम् इत्यनेन जातिः, व्यक्तिः, लिङ्गं, संख्या इति चत्वारः अर्थाः। पञ्चकम् इत्यनेन जातिः, व्यक्तिः, लिङ्गं, संख्या, कारकञ्च नाम्नः अर्थाः इति रीत्या पञ्चपक्षाः अत्र उक्ताः। तत्र प्रथमपक्षः व्याख्यायते भूषणे एकं जातिः लाघवेन तस्या एव वाच्यत्व औचित्यात् अनेकव्यक्तीनां वाच्यत्वे गौरवात्। जातिः कस्मात् स्वीक्रियते? तत्र लाघवमस्ति। किं कारणं? व्यक्तेः अनन्ताः। गौः इत्युक्ते एकस्यां व्यक्तौ शक्तिः गृह्यते तर्हि केवलं गौः इत्युक्ते अस्माभिः यस्यां व्यक्तौ शक्तिः गृहीता, सङ्केतः गृहीतः, तस्याः एव गोः ज्ञानं स्यात्। अन्यासां गोव्यक्तीनां ज्ञानं न स्यात्। एवञ्च पृथक् पृथक् ज्ञान आवश्यकं तर्हि अन्यरीत्या लक्षणया वा एवं स्वीकर्तव्यमस्ति। तदपेक्षया लाघवमस्ति। जातिः स्वीक्रियते तर्हि जात्याश्रितव्यक्तीनां सर्वासामपि ज्ञानं स्यात्। एवञ्च जातिरेव वाच्या। जातिः वाच्या तर्हि जात्या आक्षिप्तव्यक्तेरपि ग्रहणं भविष्यति। एवञ्च अनेकव्यक्तीनां वाच्यत्वं, शब्दवाच्यत्वं स्वीक्रियते तर्हि गौरवं भवति। पुनः व्यक्तीनामपि प्रत्येकत्वात् विनिगमनाविरहः इति दोषः उद्भावितुं शक्यते। तस्य खण्डनं क्रियते। न च व्यक्तीनामपि प्रत्येकम् एकत्वात् विनिगमनाविरहः। एवं हि एकस्यामेव उक्तो शक्त्यभ्युपगमे व्यक्तन्तरे लक्षणायां स्वसंवेद आश्रयत्वं संसर्ग इति गौरवम्। जात्यादौ सहाश्रयत्वमेव संसर्गः इति लाघवम्। किञ्च विशिष्टवाच्यत्वम् अपेक्ष्य नागृहीतविशेषणन्यायेन जातिरेव वाच्येति युक्तं। व्यक्तिबोधस्तु लक्षणया। एवञ्च तत्र
विभक्त्यर्थान्वयोऽपि उपपद्यते इति दिक् इति भूषणं। तत्र व्यक्तीनां प्रत्येकम् एकत्वमस्ति। अतः व्यक्तयः बहवः। जातिस्वीकारेपि जात्य अनेकव्यक्तयः आक्षिप्यन्ते। अन्यथा जात्या एकस्याः एव व्यक्तेः ज्ञानं भवति। तर्हि किं कर्तुं शक्यते? तत्र उभयोः पक्षयोः अन्यतरस्य साधिका युक्तिः विनिगमन, तादृशविनिगमन नास्ति इति वक्तुं शक्यते। परन्तु एवं स्वीक्रियते तर्हि को वा दोषः? तत्र कथं शक्त्यभ्युपगमा लक्षणा कथं स्वीक्रियते? एवं तर्हि लक्षणा स्वीक्रियते तर्हि व्यक्त्यन्तरे एवं एकस्यां व्यक्तौ इदानीं स्वीक्रियते तर्हि एकस्यां व्यक्तौ शक्तिः स्वीक्रियते। एवञ्च जात्याक्षिप्तायाः एकस्याः एव व्यक्तेः ग्रहणं स्यात् तर्ह्यपि व्यक्त्यन्तरे लक्षणा स्वीकर्तव्या। तदानीं तत्र सम्बन्धः कीदृशः, संसर्गः कीदृशः, शक्यसम्बन्धो लक्षणा इति वयं वदामः। एवञ्च सम्बन्धः कः अस्ति? स्वसमवेत आश्रयत्वं संसर्गः। स्वसमवेत आश्रयत्वम् एवञ्च व्यक्तिस्वं व्यक्तिसमवेतस्य एवञ्च व्यक्तिसमवेतायाः जातेः आश्रयः एवञ्च तादृश आश्रयत्वं संसर्गः इति गौरवं भवति। जातिः तर्हि तत्र किं भवति? जातिः अथवा तर्हि सहाश्रयत्वम् एव संसर्गः। एवञ्च जातिः एकस्यां व्यक्तौ अस्ति, अपरस्यां व्यक्तौ अस्ति, अपरस्यां व्यक्तौ अस्ति इति सर्वत्रापि एका एव जातिः। एवञ्च सर्वे एव आश्रयाः सहैव वर्तन्ते। एवञ्च सहैव आश्रयत्वं तेषाम् एवञ्च सहाश्रयत्वमेव संसर्गः इति लाघवं। किञ्च विशिष्टवाच्यत्वमपेक्षया नागृहीतविशेषणन्यायेन जातिरेव वाच्येति युक्तम्। जातिविशिष्टव्यक्तेः वाच्यत्वं स्वीकुर्मः तर्हि ततोपि युक्तं किं? नागृहीतविशेषणा बुद्धिः विशेषे उपजायते इति न्यायः अस्ति। तेन न्यायेन जातिरेव वाच्या। एवञ्च जातिः वाच्या तर्हि जातेः तत्र संसर्गेण जातेः सम्बन्धेन एतादृश न्यायेन जाति विशिष्टव्यक्तेः ज्ञानं भविष्यत्येव। अतः जातिरेव वाच्या इति कथनमेव उचितं। बोधस्तु जातिविशिष्टव्यक्तेः भवत्येव। व्यक्तिबोधः लक्षणया भवति। एवञ्च लक्षणया अर्थः व्यक्तिः भवति तर्हि तत्र विभक्त्यर्थस्य अन्वयः कथं भवति इति तर्हि वृत्त्या लब्धे प्रकृत्यर्थे प्रत्ययार्थस्य अन्वयः। वृत्तिः नाम शक्ति लक्षणा अन्यतरा। एवञ्च लक्षणयापि बोधिते, लक्षणयापि अर्थे ज्ञाते, तस्मिन्नर्थे विभक्त्यर्थस्य अन्वयः उपपद्यते इत्येव स्वीकार्यं। तत्र एकम् इति पक्षे
एकं नामार्थः एकः इति पक्षे जातिः इति इदानीम् उक्तम् अथवा अस्तु केवला विकृतिः तत्र भूषणसारे उच्यते यद्वा केवलव्यक्तिरेवैक शब्दार्थः अत्र एकमित्यस्य अर्थः केवलव्यक्तिरेव केवलव्यक्तिपक्षे एव अनुग्रहणस्यैकशेषस्य च आरम्भेण तस्यापि शास्त्रसिद्धत्वात् व्यक्तिः एव नामार्थ इति पक्षः अपि शास्त्रसिद्धः कथं पाणिनिना अणुदित्सवर्णस्य च अप्रत्ययः इति सूत्रं विहितं यदि जातिः अर्थः तर्हि अण् आ इ उ इत्यादीनाम् आ इ उ इत्यादीनाम् इत्युक्ते लण् पर्यन्तं ये वर्णाः भवन्ति तेषां तत्र वाच्यत्वेन जातिः स्वीक्रियते तर्हि केवलम् अ इत्युक्ते तेन जातिविशिष्टानां व्यक्तीनां सर्वेषामपि ग्रहणं भवति चेत् तत्र सवर्णग्रहणार्थं सूत्रे पृथक् अन्ग्रहणं न कर्तव्यं परन्तु सूत्रकारः सूत्र आरब्धवान् अणुदित्सवर्णस्य अप्रत्ययः इति अतः व्यक्तिपक्षः अपि व्यक्तिः अर्थः इत्यपि वाच्यः इत्यपि सूत्रकारस्य मतम् अस्ति युक्तं चैतत् व्यवहारेण व्यक्तावेव तद्ग्रहणात् तत्र अन्ग्रहणम् अणुदित्सवर्णस्य अप्रत्ययसूत्रे तद्वत् एकशेषः अपि अस्ति तत्रापि एवमेव अस्ति कथं स्वरूपाणाम् एकशेषे एकविभक्तौ जातिः एव तर्हि खडः इत्युक्ते तत्र खडत्वजातिः अर्थः खडत्वजात्याक्रान्तानां सर्वेषां खडविशेषाणाम् अर्थात् सर्वासां खडव्यक्तीनामपि ज्ञानं भवति तर्हि तत्र द्विवचनविधानं द्वयोः बहुवचनविधानं बहुषु किमर्थम् एवञ्च स्वरूपाणाम् एकशेषे एकविभक्तौ इति सूत्रारम्भेणापि व्यक्तिपक्षः स्वीकृतः अस्ति जातिपक्षः अपि स्वीकृतः तत्रापि प्रमाणमस्ति व्यक्तिपक्षः अपि स्वीकृतः इति इत्यत्र सन्देहो नास्ति युक्तं चेतत् किं कारणं व्यवहारेण व्यक्तावेव तद्ग्रहणात् व्यवहारेण इदानीं गामानय इत्यादि व्यवहारे केवलं व्यक्तेः एव ज्ञानं भवति व्यक्तेः एव ग्रहणं भवति गामानय इत्युक्ते गोव्यक्तिमेव आनयति कश्चित् अतः तत्र व्यक्तिरेव वाच्यः इति पक्षः उचितः सम्बन्धितावच्छेदिकायाः जातेः ऐक्यात् शक्तिरप्येकैवेति न गौरवमति तत्र एकैकस्यां व्यक्तौ एव शक्तिरस्ति चेदपि तत्र सम्बन्धितावच्छेदिका शब्द अर्थयोः सम्बन्धावच्छेदिका जातिः एका इति गौरवमपि नास्ति न चैवं खडत्वमपि वाच्यं स्यात् शक्यतावच्छेदकत्वात् तदानीं सन्देहः स्यात् खडत्वमपि तत्र वाच्यं स्वीकर्तव्यं
തഥാ ച നാഗൃഹീതവിശേഷണന്യായാത് തദേവ വാച്യം അസ്തുതി ശങ്ക്യം. എവഞ്ച തത്ര ആശങ്ക ഉദ്ഭാവിത ന ചൈവം ഘടത്വമപി വാച്യം സ്യാത് ശക്യതാവിച്ഛേദകത്വാത് തഥാ ച നാഗൃഹീതവിശേഷണന്യായാത് തദേവ വാച്യം അസ്തുതി ശങ്ക്യം. ഘടത്വമേവ വാച്യം ഘടശബ്ദസ്യ ഇതി ശങ്കാ ന കരണീയ. അകാരണത്വേപി കാരണതാവച്ഛേദകത്വാത് ലക്ഷ്യത്വേപി ലക്ഷ്യതാവച്ഛേദകത്വാത് തഥാ അത്രാപി സംഭവാത്. കാരണത്വം വിനാപി അവച്ഛേദകത്വം തത്വത് ശക്യതാവച്ഛേദകത്വം ഭവതി. തദ്വത് ലക്ഷ്യതാവച്ഛേദകത്വമപി ഭവിഷ്യതി, ചിന്ത നാസ്തി. एवं व्यक्तिपक्षेपि जातिर्वाच्या स्यात् इति नोचितम् इत्येव उक्तं च आनन्त्येपि भावानाम् एकं कृत्वा उपलक्षणं शब्दः सुकरसम्बन्धो न च व्यभिचरिष्यति इति. एषा कारिका कुमारिलभट्टस्य अरुणाधिकरणे भावानां पदार्थानाम् अर्थात् व्यक्तीनाम् आनन्त्येपि अनन्तत्वेपि एकं जातिरूपं धर्मम् उपलक्षणं कृत्वा खडादिः शब्दः सुकरसम्बन्धः एवञ्च तत्र शक्तिग्रहः सुकरः असम्बद्धां व्यक्तिं न बोधयति न च व्यभिचरिष्यति. शब्दः सुकरसम्बन्धः, शब्दस्य शक्तिग्रहः सुकरः एवञ्च तत्र शब्दः न च व्यभिचरिष्यति इत्यस्य अर्थः असम्बद्धां व्यक्तिं न बोधयति. एवञ्च उपलक्षीभूतधर्मेण सकलव्यक्तीनाम् अनुगमात् इत्येव आशयः मीमांसकस्य कुमारिलभट्टस्य अरुणाधिकरणवाक्यस्य अर्थः. इदानीं भूषणसारः पुनरपि वदति वस्तुतस्तु न ह्याकृतिपदार्थकस्य द्रव्यं न पदार्थः इति भाष्यात् विशिष्टं वाच्यम्. एकमित्यस्य च अयमभिप्रायः शक्तिज्ञाने च विषयावच्छेदिका जातिरेकैव. तथा च खडत्वप्रकारः खडत्वविशिष्टबोधे खडत्वांशे अन्य अप्रकार खडत्वशक्ति ज्ञानत्वेन हेतुतेति कार्यकारणभाव इत्यादि प्रपञ्चितं भूषणे. भाष्ये अस्ति न हि आकृतिपदार्थकस्य द्रव्यं न पदार्थः. यः आकृतिं पदार्थत्वेन स्वीकरोति तस्य द्रव्यं न पदार्थः इति न चिन्तनीयम्. आकृतिः नाम जातिः, यस्य पदार्थः नामार्थः जातिः तस्य द्रव्यम् अपि पदार्थः. द्रव्यं नाम व्यक्तिः, व्यक्तिः अपि पदार्थः न इति न चिन्तनीयम्. एवञ्च भाष्यस्य आशयः विशिष्टं वाच्यं. जातिविशिष्टा व्यक्तिः, जातिविशिष्टं द्रव्यं वाच्यम्. एकमित्यस्य च एवम् अभिप्रायः शक्तिज्ञाने विषयावच्छेदिका जातिः एकैव. एवञ्च खडपदात् अर्थबोधे एवञ्च शक्तिज्ञाने विषयावच्छेदिका खडपदविषयावच्छेदिका
का जातिरेव, सा जातिः एका एव। एवञ्च तत्र खडत्वे ज्ञाते खडत्वविशिष्टव्यक्तेः ज्ञानं भवति इति आशयः। एवं व्यक्तिः अपि अर्थः, व्यक्त्या साकं जातिः अपि अर्थः इति नामार्थद्वयं वर्तते। एवञ्च द्विकमित्यनेन एष पक्षः अवतारितः। जातिव्यक्ति द्विकम् एकं द्विकमित्यनेन द्वौ अर्थौ स्वीकृतौ। जातिव्यक्ति जातिः व्यक्तिश्च। एवं तत्र एक इत्यर्थः स्वीकृतः, जाति इत्यर्थः स्वीकृतः। तत्र उभयत्रापि विरोधपरिहारः जात्याक्षिप्तव्यक्तेः ग्रहणं भवति इत्यनेन एवमेव स्वीकर्तुं शक्यते। अनन्तरं त्रिकम् इति पक्षः। पूष्णसारे उच्यते त्रिकमिति जातिव्यक्तिलिङ्गानि इत्यर्थः। सत्त्वरजस्तमोगुणानां साम्यावस्था नपुंसकत्वम्, आधिक्यं पुंस्त्वम्, अपचयः स्त्रीत्वं, तत्तच्छब्दनिष्ठं तत्तद्वाच्यं च तमेव विरुद्धधर्ममादाय तडादिशब्दाः भिद्यन्ते। इदानीं लिङ्गमपि शब्दवाच्यं, नामशब्दस्य वाच्यं जातिः अस्ति, व्यक्तिः अस्ति, पुनः लिङ्गमपि स्वीक्रियते। लिङ्गं नाम किं? लोकव्यवहारे लिङ्गमिति पदार्थनिष्ठं भवति, परन्तु शब्देषु भाषायां लिङ्गम् अर्थनिष्ठं न। बहुषु पदार्थेषु लिङ्गानुसारेण तद्वाचकपदानि वर्तन्ते, सत्यं, परन्तु सर्वत्र एवं न। एवञ्च लौकिकलिङ्गरहितानामपि शब्दे लिङ्गं दृश्यते। अतः लौकिकपदार्थनिष्ठलिङ्गापेक्षया शब्दानां लिङ्गं भवति इति न चिन्तनीयम्। एवं तर्हि कथं व्याख्यातुं शक्यते? तत्र एकः पक्षः स्तनकेशवती नारी लोमशः पुरुषस्मृतः। तादृशलक्षणं तु एवञ्च जन्तुषु साधयितुं शक्यते। पुनः सर्वत्रैव एवं न, जन्तुषु अपि सर्वे शब्दाः एवं लिङ्गानुसारेण इति नास्ति व्यवस्था। क्वचित् स्त्रीलिङ्गशब्दः अपि पुंद्योतनाय अस्ति, पुंलिङ्गशब्दः अपि स्त्रीबोधनाय। दाराः इति पुंलिङ्गबहुवचनं भार्याविषये एवमपि लोके दृश्यते। अतः तादृशलिङ्गलक्षणं शास्त्रीयं नास्ति, भाषायां न स्वीकर्तुं शक्यते। अतः अपरं लक्षणमपि भाष्ये उक्तं, सत्त्वरजस्तमोगुणानां साम्यावस्था नपुंसकत्वम्। सर्वेषु जीवेषु, न केवलं सर्वेषु जीवेषु, सर्वेषु पदार्थेषु अपि
सत्वरजस्तमो गुणाः सन्ति, त्रयो गुणाः सन्ति। तेषां त्रयाणापि गुणानां साम्यावस्था नपुंसकत्वं, गुणानाम् आधिक्यं पुंस्त्वं, गुणानाम् अपचयः न्यूनत्वं स्त्रीत्वं, तत्तच्छब्दनिष्ठं तत्तद्वाच्यञ्च तादृश नपुंसकत्वं पुंस्त्वं स्त्रीत्वम् इत्येतत् तत्तच्छब्दनिष्ठं तत्तद्वाचकशब्दनिष्ठं भवति, तत्तद्वाच्यं च भवति। एवञ्च तमेव विरुद्धधर्ममादाय तडादिशब्दाः विद्यन्ते। तडशब्दः सर्वेषु लिङ्गेषु भवति। तटः इति पुल्लिङ्गे, तटी इति स्त्रीलिङ्गे, तटमिति नपुंसकलिङ्गे। एवञ्च विरुद्धधर्ममादाय एवं शब्दः भिद्यते। एवं सत्वरजस्तमोगुणानाम् आधिक्यं तटे स्वीकृत्य तटः इति प्रयोगः, न्यूनत्वं स्वीकृत्य तटी इति व्यवहारः, गुणानां साम्यावस्थां स्वीकृत्य तटमिति व्यवहारः। भूषणविषये केषाञ्चिदनेकलिङ्गत्वव्यवहारस्तु समानानुपूर्वीयत्वेन शब्दानाम् अभेदारोपात्। केषाञ्चित् अनेकलिङ्गत्वव्यवहारः, तटशब्दः उदाहरणम्। अनेकलिङ्गः शब्दः इति वयं वदामः। एकः शब्दः वा, एकः शब्दः एव वा, एकः शब्दः तटः इति पुल्लिङ्गे, तटी इति स्त्रीलिङ्गे, तटमिति नपुंसकलिङ्गे वा, अथवा एते सर्वे शब्दाः भिन्नाः भिन्नाः एवेति कृत्वा भूषणसारकारः वदति। तत्र विद्यमानानां वर्णानाम् आनुपूर्वी एका, समानानुपूर्वीकत्वेन एकत्वं शब्दस्य स्वीक्रियते। वस्तुतः एते शब्दाः भिन्नाः। तटशब्दः, तडीशब्दः, तटमिति शब्दश्च भिन्नतया स्वीकर्तव्याः। पुनः एकः शब्दः इति कथं नानालिङ्गः, अनेकलिङ्गः, त्रिलिङ्गः एकः शब्दः इति कथं ज्ञायते। एवञ्च केचन शब्दाः सन्ति लिङ्गद्वये, एवञ्च लिङ्गद्वयविशिष्टः एकः शब्दः इति व्यवहारः। अर्थर्थशब्दः पुल्लिङ्गे, पुनः नपुंसकलिङ्गे च, एवञ्च द्विलिङ्गः शब्दः इति व्यवहारः। वस्तुतः तत्र शब्दद्वयमेव, केवलं वर्णानाम् आनुपूर्वीं समानां दृष्ट्वा एकः शब्दः इति व्यवहारः। एवं तत्र एकत्वम् आरोप्यते। केषाञ्चित् अनेकलिङ्गत्वव्यवहारस्तु समानानुपूर्वीकत्वेन शब्दानाम् अभेदारोपात्, अभेदः आरोप्यते। एवञ्च पदार्थपदे पुंस्त्वमेव। पदार्थः इति वयं वदामः। लोके विद्यमानानां सर्वेषामपि वस्तूनां कृते पदार्थः इति व्यवहारः। तत्र पदार्थशब्दस्य पुंस्त्वमेव। व्यक्तिः इति वयं वदामः। तत्र एकैकस्य
वस्तुनः प्रतिपादनाय समानरीत्या समानजात्या वर्तमानानां बहूनां पृथक् पृथक् बोधनाय वयं व्यक्तिः इति वदामः. वस्तुतः व्यक्तिपदे स्त्रीत्वमेव. तद्वत् वस्तु इति पदमस्ति, वस्तुपदे नपुंसकत्वमेव. एवं सर्वत्रैव व्यवहारः एवं भवति. एकं वस्तु दृष्ट्वा वस्तुबोधकः शब्दः अथवा वस्तुनः अर्थबोधः पदार्थः एकलिङ्गिशब्दः स्यात्, पुंलिङ्गयुक्तः स्यात् कदाचित्. तत्र तदेव वस्तु उद्दिश्य अयं पदार्थः इति व्यवहारः. तदेव वस्तु उद्दिश्य इयं व्यक्तिः इति व्यवहारः. तदेव वस्तु उद्दिश्य इदं वस्तु इति व्यवहारः लोके सम्भवति. घटः इत्यस्ति, घटशब्दस्य लिङ्गं पुंलिङ्गं भवति, परन्तु घटं निर्दिश्य कश्चन वदति इदं वस्तु. एवञ्च एक एव घटः तत्र अस्ति इति कृत्वा इयं व्यक्तिः इति तस्य विषये प्रयोगः. एवञ्च कश्चन पुरुषः अस्ति, इतरपुरुष अपेक्षया भिन्नः सः. एवञ्च तस्य बोधनाय इयं व्यक्तिः इति व्यवहारः. देवदत्तः कश्चन पुरुषः, देवदत्तमधिकृत्य इयं व्यक्तिः इति व्यवहारः अस्ति. तत्र स्त्रीलिङ्गव्यक्तिशब्दस्य प्रयोगः. स्त्रीलिङ्गव्यक्तिशब्देन तत्र देवदत्तस्य परामर्शः सम्भवति. तादृशव्यवहारः अस्ति. एवमेव तटः तटी तटमिति उपपद्यते. तत्र अभेदम् आरोप्य व्यवहारः. केवलं तत्र आनुवूर्यिकत्वस्य समानता अस्ति, समानवर्णाः सन्ति इत्येव. तच्च लिङ्गम् अर्थपरिच्छेदकत्वेन अन्वेतीति पश्वादिशब्दोक्तं पशु स्त्रियां नास्तीति पशुनेत्यादिविधिर्न छाग्यादीनाम् अङ्गत्वेन प्रयोजयतीति विभावनीयम्. इदानीं क्वचित् लिङ्गेन, शब्दस्य लिङ्गेन अर्थस्यापि अवच्छेदः कर्तुं शक्यते वा न वा. एवं तत्र लिङ्गं कीदृशं लिङ्गं, शब्दनिष्ठं लिङ्गम् अर्थपरिच्छेदकत्वेन अन्वेति इति पश्वादिशब्दोक्तं पशु स्त्रियां नास्ति इति पशुना इत्यादि विधिः न छाग्यादीनाम् अङ्गत्वेन प्रयोजयतीति विभावनीयम्. पशुना यजेत इत्यस्ति. पशुना यजेत इत्यत्र पशुत्वं स्वीक्रियते, पशुनिष्ठ तत्र संख्या स्वीक्रियते, तत्र पशुनिष्ठलिङ्गं च स्वीक्रियते. पशुशब्दः स्त्रियां न वर्तते. एवं पशुना यजेत इत्यत्र पशुः स्वीकरणीयः. एवञ्च पशुत्वसामान्यं स्वीकृत्य
छागी अपि पशुः भवति, छागः अपि पशुः भवति। अतः छागस्य आलम्बनं करणीयं वा, यागे छागः स्वीकरणीयः वा, अथवा छागी अपि स्वीकर्तुं शक्यते वा? छागस्य वपया होमं करणीयम् इति वा, छाग्याः अपि वपया होमं कर्तुं शक्यते वा? तत्र पशुना इत्यत्र एकत्वमपि विवक्षितं, पुंस्त्वमपि विवक्षितमिति मीमांसकाः। पुंस्त्वं विवक्षितमित्यतः स्त्रीपशुकर्णकयागात् न अदृष्टसिद्धिः। छागस्य पुंस्त्वविशिष्ट छागस्य यागे उपयोगेनैव अदृष्टस्य अपूर्वस्य सिद्धिर्भविष्यति। एवं तादृश स्त्रीलिङ्गस्य स्त्रीव्यक्तौ अपि न अन्वेति इति कारणेन छागी अङ्गत्वेन, छागीम् अङ्गत्वेन न प्रयोजयति वाक्यं पशुना यजेत इति वाक्यं केवलं पुंस्त्वविशिष्ट छागादिमेव यागाङ्गत्वेन प्रयोजयति। न च व्यक्त्यादिशब्दोक्तलिङ्गस्यैव पश्वादिशब्दोक्तस्यापि साधारण्यं शङ्क्यं। तत्र सन्देहः। व्यक्तिः इत्युक्ते पुरुषविषयेपि इयं व्यक्तिः इति प्रयोगः। एवञ्च पशुव्यक्ति इत्युक्ते अथवा गोव्यक्तिः इत्युक्ते पुरुषस्यापि व्यवहारः, स्त्रियाः अपि व्यवहारः, स्त्रियाः अपि वाच्यत्वं, पुरुषस्यापि वाच्यत्वं। तर्हि तद्वत् व्यक्तिशब्दस्वीकारे व्यक्तिशब्दस्य स्त्रीलिङ्गत्वेपि नित्यस्त्रीलिङ्गत्वेपि व्यक्तिशब्दः पुरुषेपि प्रयुज्यते। तद्वदत्र पशुशब्दप्रयोगे भवति वा न वा? पशुशब्दस्य नित्यपुल्लिङ्गत्वात्, पशुशब्दस्य नित्यपुंलिङ्गत्वे एवं प्रमाणाभावः इति अस्ति। तत्र कथमस्ति? पश्वा नतायुं गुहाचरन्तं पश्वेनृतेभ्यो यथा गावे इत्यादि वेदे दर्शनमस्ति। पश्व इति प्रयोगः अस्ति। पशुशब्दः केवल पुंलिङ्गे एव भवति तर्हि पश्वा इति नागच्छति, पशुना इत्येव भवति। पश्वे इति चतुर्थी न भवति, पशवे इति प्रयोक्तव्यं। वेदे एवं दृश्यते। पश्वा इति प्रयोगः, पश्वे इति प्रयोगः, किञ्च स्त्रीलिङ्गप्रयोगः दृश्यते। मीमांसायां चतुर्थे पशुना यजेते इत्यत्र एकत्वपुंस्तयोर्विवक्षितत्वात् न अनेकपशुभिः पशुस्त्रिया वा यागः इति प्रतिपादितत्वाच्च। एवञ्च पशुना इत्यत्र वस्तुतः लिङ्गम् अर्थपरिच्छेदकत्वेन अन्वेति इति न वक्तव्यं। यतः
पश्शब्दः अपि अन्यस्मिन् अर्थे वर्तते। अतः मीमांसकादिमतानुसारेण पुंस्त्वविवक्षा एव पशुना इत्यत्र अस्ति इति स्वीकृत्य व्याख्यानं करणीयम्। अत एव स्त्रीत्वविशिष्टपशुकरणकयागाद् न अपूर्वसिद्धिः। मीमांसायां चतुर्थे पशुना यजेदेत्यत्र एकत्वपुंस्तयोर्विवक्षितत्वात् न अनेकपशुभिः पशुस्त्रिया वा यागः इति प्रतिपादितत्वात्। मीमांसकाः एवं स्थापितवन्तः एकत्वविवक्षितं पुंस्त्वविवक्षितम्। अतः तत्र पशुस्त्रिया यागः न उचितः, न उक्तः, अनेकपशुकर्णकयागोऽपि न उद्दिष्टः। पुनः शब्दस्य लिङ्गः शब्दस्य लिङ्गं यत्किमपि भवतु, पदार्थस्य लिङ्गः भिन्नः चेदपि व्यक्तिः पदार्थः इत्यादि शब्दाः सर्वेषां वस्तूनां परामर्शाय उपयुज्यन्ते। वस्तुस्तु विशेषविद्यभावे उप्रत्ययान्तानां पुंस्त्वस्य व्याकरणनिर्णीतत्वात् वेदभाष्येऽपि जसादसु छन्दसि वा वचनमिति नाभाव अभाव इत्युक्तेः पशुशब्दस्य नित्यपुंस्त्वनिर्णयात् प्रकृते छागो वा मन्त्रवर्णादिति न्यायेनैव निर्णयः। ई मीमांसकानां वचनेन एव तत्र विवक्षया अर्थः न स्वीकर्तव्यः। वस्तुतः एवं भवति, विशेषविधिः न भवति तर्हि उप्रत्ययान्ताः शब्दाः पुंस्त्वविशिष्टाः इति व्याकरणे निर्णयः। तद्वत् जसादिषु छन्दसि वा वचनमिति, जसादिषु छन्दसि वा इति नाभावस्य अभावः भाष्ये उक्तः। आङो नास्त्रियाम् इति सूत्रं, परन्तु जसादिषु छन्दसि वा वचनमित्युक्तेः तत्र नाभावादि तत्र विकल्पेन छन्दसि। एवं पशुशब्दः नित्यपुंलिङ्गः। अतः पश्वा इति कथं, पश्वे इति कथं, जसादिषु छन्दसि वावचनमिति वार्तिकेन इति ज्ञातव्यम्। पुंलिङ्गे एव पशुशब्दः अस्ति इति निर्णयः अस्माकम्। अतः प्रकृते छागो वा मन्त्रवर्णात्, छागो वा मन्त्रवर्णात् इत्यस्ति। मन्त्रवर्णो हि छागस्य वपाय मेधसः इति श्रूयते। तत्र छागस्येपि छाग्याम् असम्भावितमिति भवति। ततः पुंस्त्वनिर्णयति विस्तरेण प्रपञ्चितं भूषणे। तत्र छागस्य वपायः मेधसः इति अस्ति। अतः मन्त्रवर्णः अस्ति। अतः छागस्य पुंस्त्वविशिष्टस्यैव निर्णयः। छाग्याम् असम्भावितम् इति छाग्याः यागः न भवति। एवं पशुशब्दस्य विषये निर्णयः कृतः। पशुशब्दोऽपि
केवलं पुंस्त्वविशिष्टः। एवं तर्हि पशुः इति प्रयोगः स्त्रीत्वविशिष्टे गेवि अपि सम्भवति, छाग्यामपि सम्भवति। पुनः अन्यथा निर्णयः आवश्यकः। पुंस्त्वविशिष्टशब्दः स्त्रीत्वविशिष्टेपि प्रयोक्तुं शक्यते, एवञ्च पुंस्त्वविशिष्टेन स्त्रीत्वविशिष्टस्यापि परामर्शः कर्तुं शक्यते। तर्हि तत्र पुंस्त्वविशिष्टस्य कस्यचन शब्दस्य प्रयोगे स्त्रीत्वविशिष्टस्य ग्रहणं मा भूत्, तर्हि तत्र अन्यः मार्गः स्वीकर्तव्यः, तत्र निर्णयः अन्यप्रमाणेन स्वीकर्तव्यः। अत एव तत्र विवक्षा स्वीकर्तव्या। एवं अत एव तत्र पुंस्त्वं विवक्षितं, पुंस्त्वमेव विवक्षितम्, एकत्वमेव विवक्षितम् इत्यादि प्रतिपादितम्। अनन्तरं एतावत्पर्यन्तम् एकं त्रिकम्, एकं द्विकं त्रिकम् इति त्रयः पक्षाः उक्ताः। अनन्तरं चतुष्कम् इत्यस्य व्याख्यानं भूषणसारकारेण आरभ्यते। चतुष्कं संख्यासहितं त्रिकम् इत्यर्थः। तदनन्तरं पञ्चकं कारकसहितं चतुष्कम् इत्यर्थः। ननु अन्ये व्यतिरेकाभ्यां प्रत्ययस्यैव तद्वाच्यम्। इदानीं चतुष्कं संख्यासहितं त्रिकं, पुनः पञ्चकं कारकसहितं चतुष्कम्। इदानीं संशयः, अन्ये व्यतिरेकाभ्यां प्रत्ययस्यैव तद् वाच्यम्। तत एव लिङ्गादीनाम् उपस्थितौ प्रकृतिवाच्यत्वे मानाभावात् चेति चेत् सत्यम्। प्रत्ययः अस्ति, स्त्रीप्रत्ययाः सन्ति, एवञ्च स्त्रीत्वस्य प्रतीतिः स्त्रीप्रत्यययोगे, एवञ्च स्त्रीत्ववाचकत्वं प्रत्ययस्य। यत्र स्त्रीप्रत्ययः अस्ति, छागी इत्यस्ति, एवञ्च स्त्रीबोधकत्वं तत्र प्रत्ययस्य। तद्वत् संख्याबोधः एकवचनेन स्वादिभिः एकवचनैः प्रत्ययैः एकत्वसंख्यायाः बोधः भवति, द्विवचनप्रत्ययैः द्वित्वसंख्यायाः बोधः भवति, बहुवचनैः प्रत्ययैः बहुत्वसंख्यायाः बोधः भवति। तादृशबोधः अपि प्रत्ययसत्त्वे एव। अतः अन्ये व्यतिरेकाभ्यां प्रत्ययवाच्यं लिङ्गं, प्रत्ययवाच्या संख्या, पुनः कारकमपि एवं। द्वितीया अस्ति तर्हि कर्म इति ज्ञानं, तृतीया अस्ति तर्हि कारणमिति ज्ञानम् अथवा कर्ता इति ज्ञानम्। एतत् सर्वं प्रत्ययान्वये, प्रत्ययव्यतिरेके तादृशज्ञानं नास्ति इति कृत्वा अन्ये व्यतिरेकाभ्यां प्रत्ययस्य वाच्यम् एवञ्च लिङ्गसंख्याकारकाणि प्रत्ययवाच्यानि एवञ्च प्रकृतिवाच्यत्वे
വാച്യാനി താനി ഇത്യത്ര കിം മാനം തദേവ പൂർവസാരെ ഉച്യത്തെ നനു അന്വേ വ്യതിരേകാഭ്യാം പ്രത്യസ്യൈവ തദ് വാച്യം തതഃ ഏവ ലിംഗാദിനം ഉപസ്ഥിതൗ പ്രകൃതിവാച്യത്വേ മാനാഭാവാച്ച ഇതി ചേത് സത്യം. പ്രകൃത്യർത്ഥഃ ലിംഗം, പ്രകൃത്യർത്ഥഃ സംഖ്യ, പ്രകൃത്യർത്ഥഃ കാരകം ഇത്യത്ര കിം മാനം? മാനം നാസ്തി. അतः പ്രത്യയസന്നിധാനെ एव एतेषां ज्ञानं भवति. सत्यम् इति अङ्गीकृत्य पुनः अस्माकं वैयाकरणानां पक्षः उच्यते. प्रत्ययवर्जिते दधि पश्य. दधि पश्य इति प्रत्ययम् अजानतः अपि बोधात् प्रकृतेरपि वाचकत्वं कल्प्यते. दधि पश्य इत्यत्र पश्य इत्यनेन ज्ञायते दधि कर्म इति. एवञ्च कर्मरूपकारकत्वं दधिशब्दे वर्तते. एवं प्रकृतेरेव वाचकत्वं कर्मवाचकत्वम् अपि अस्ति. एवञ्च कारकस्य वाचकः भवति, वाचिका भवति प्रकृतिः. नाम कारकवाचकं भवति. पुनः लिङ्गानुशासनस्य प्रकृतेरेव दर्शनात्. लिङ्गानुशासनमपि प्रकृतेः एव. प्रकृतेः एव न प्रत्ययस्य. लिङ्गानुशासने शब्दानामेव, प्रकृतिभूतानां शब्दानामेव लिङ्गम् अनुशिष्यते. अत एव येषु पक्षेषु न निर्बन्धः प्रत्ययस्य एव वाचकतायाः युक्तत्वात्. येषु पक्षेषु निर्बन्धः नास्ति. एवञ्च प्रत्ययस्य एव वाचकतायाः युक्तत्वं त्यक्त्वा एवं स्वीकर्तुं न शक्यते. यत्र क्वचित् प्रत्ययं विनापि प्रत्ययेन उद्दिष्टः अर्थः, प्रत्ययेन विहितः अर्थः दृश्यते. ज्योतिका वाचिका वासुर्द्वित्वादीनां विभक्तेः. विभक्तेः द्वित्वादीनां वाचिका वा द्योतिका वा इति वाक्यपदीये पक्षद्वयस्य व्युत्पादनात्. अतः यदि प्रकृतेः अर्थः द्वित्वादिकं तर्हि तत्र प्रत्ययः किमर्थः? प्रत्ययः द्योतकः. एवञ्च विभक्तिः द्योतिका भवति. द्वित्वादीनां द्योतिका भवति विभक्तिः. यदि तत्र प्रकृतिवाच्यं कारकत्वं, प्रकृतिवाच्यं कारकं, प्रकृतिवाच्यं प्रकृतिवाच्या संख्या इति न स्वीक्रियते तर्हि प्रत्ययसन्निधाने एव तादृश अर्थाः प्रतीयन्ते. तर्हि प्रत्ययानां वाचकत्वं विभक्तेः वाचिकाः इति. शास्त्रे इति बहुषु स्थलेषु व्युत्पादनं व्यञ्जयितुं तत्र शास्त्रे व्यवस्थितम् इत्युक्तं. कारिकायां प्रथमम् एकं द्विकं त्रिकं चतुष्कं पञ्चकं तथा
നാമാർത്ഥൈതി സർവേപി പക്ഷാः ശാസ്ത്രേ വ്യവസ്ഥിതാः ശാസ്ത്രേ നിരൂപിതാः ഇത്യുക്തം. തത്ര ശാസ്ത്രേ इति बहुषु स्थलेषु व्युत्पादनं व्यञ्जयितुम् अस्माकं शास्त्रे व्याकरणशास्त्रे भाष्यादिषु बहुषु स्थलेषु एतत् सर्वमपि प्रतिपादितम्. एवञ्च प्राधान्येन सरूपसूत्रादौ व्यक्तं सरूपाणाम् एकशेषे एकविभक्तौ इत्यादिषु सूत्रेषु तद्विषये एतद्विषये नामार्थविषये प्रतिपादनम् अस्ति. तत्सर्वं ततः एव ग्राह्यम्.